प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ खड्गं चक्रगदेषु चाप परिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्धदतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत् स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकथ्यतेष्टमः निशामयत्तदुत्पत्तिं विस्तराकदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवे स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरतो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वोरसान् बभूव शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवत्युद्धम् अतिप्रबलदण्डिना न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागः तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपते एकाकी हयमारुह्य जगामगहनं वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसा प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतना मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हितम् मद्भृत्यैस्तैरसद्भृत्तैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ते सदा मदा मम वैर्वशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेत्य
कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितस्सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वैषम्येकं ददर्श सपृष्टस्तेन कस्त्वं वो हेतुश्चागमनेत्रक सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतं वैश्य प्रश्रयावनतो नृपम् वैश्योवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्धारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थिता किन्नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतम् कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुता राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम् वैश्योवाच एवमेतद्यथा प्राह भवानस्मत्कथं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृता पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतान्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनः तेष्वपि तेषु निष्ठुरम् मार्कण्डेयोवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽस्यो स च पार्थिव सत्तमा कृत्वा तुतो यथा न्यान्यम् यथार्हं तेन संविदम् उपविष्टो कथा काश्चित् चक्रतुर्वैश्य पार्थिवो राजोवाच भगवन् स्वामहं प्रष्टुम् इच्छाम्येकं वदस्वत दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैः दारैर्भृत्यैस्तथोञ्जितः स्वजनेन च सन्त्यक्तः तेषु हार्दी तथाप्यते एवमेष तथाहं च
द्वावप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचित् रात्रावन्दास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यम् किं तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयो ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपेक्षुधा मानुषामनुजव्याघ्र साभिलाषासु तान् प्रति लोभात् प्रत्युपकाराय दन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिता महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पते महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसे देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुर्भूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवान् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिः बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगते कार्णभिकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरौ विख्यातौ मधुकैटभौ विष्णुर्कर्णमलोद्भूतौ हन्तुं ब्रह्माण्डमुद्यतौ सनाभिकमले विष्णु स्थितो ब्रह्मा प्रजापतिः
दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरिर्नेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभो। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर् मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरे स्वं त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पातात्यो जगत् सोऽपि नेत्रावशं नीतः कस्त्वां स्तोतुमीश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कार्यतास्ते यतोऽतस्त्वां कस्तोतुं शक्तिमान् भवेत् स्वात्वमित्थं प्रभावै स्वयि उदारे देवि संस्तुता मोहयैतो दुराधर्षौ असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी
नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सद्ददृशे च तौ मधुकैटभौ दुरात्माना अतिवीर्यपराक्रमो क्रोधरक्ते क्षणा वक्तुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरे 5 वर्षसहस्राणि बाहुप्रहरणो विभो ताव्यप्यति बलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो म्रियतामिति केशवम्। श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपे किमन्येन वरेणात्र एतावद्देवृतं मम। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षण आवां जहीन यत्रोर्वी सलिलेन परिप्लुता। ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।